नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। केन्द्रसर्वकारेण केन्द्रशासितप्रदेशे लद्दाखे 5 नवमण्डलानि निर्मातुं निर्णयः कृतः। गृहमन्त्रिणा अमितशाहेन उक्तं यत् लद्दाखस्य जनानां कृते प्रचुर अवसरनिर्माणाय सर्वकारः प्रतिबद्धः अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अपि अस्य निर्णयस्य प्रशंसा कृता। देशे सर्वत्र जन्माष्टमीपर्व महता उत्साहेन भक्त्या च आचरितः। श्रीकृष्णस्य दर्शनार्थं मन्दिरेषु भक्ताः बहुसंख्येन एकत्रिताः अभवन्। अस्मिन् अवसरे राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च जन्माष्टमीदिने देशवासिनां कृते शुभाशयाः अयच्छन्। वित्तमन्त्री निर्मला सीतारमणः सिङ्गापुरे वित्तीयक्रियाकार्यदलस्य अध्यक्षं टी राजकुमारेण अमिलत्। वित्तमन्त्री टी राजकुमाराय सफलकार्यकालस्य समाप्त्यवसरे शुभकामनाः प्रदत्तवती। रक्षामन्त्री राजनाथसिंहः अमेरिकादेशस्य यात्रावधौ अन्तिमदिने राष्ट्रीयनागरिक अधिकारसङ्ग्रहालयं गत्वा टेनेसी देशस्य मेम्फिसनगरे भारतीयसमुदायेन सह संवादं कृतवान्। भारतीयमूलस्य जनैः सह संवादं कुर्वन् असौ भारतीयसमुदायस्य उपलब्धीनां समाजे, विज्ञाने, अर्थव्यवस्थायां च तेषां योगदानस्य प्रशंसाम् अकरोत्। हिमाचलविधानसभायाः प्राइवेट् सत्रम् अद्यतः प्रारभ्यते। अस्मिन् सत्रे 38,उत्तर-900 प्रश्नाः श्रोतुं गच्छन्ति। एते प्रश्नाः ऑनलाइन ऑफलाइन माध्यमेन विधानसभापर्यन्तं प्राप्ताः सन्ति। अस्मिन् समये प्राइवेट् सत्रे 10 सभाः भविष्यन्ति इति विधानसभा अध्यक्षः कुलदीपसिंह पठानिया उक्तवान्। अस्य वर्षस्य पेरिस् पैरालिम्पिकः श्वः आरभ्यते। प्राप्तवार्तानुसारं बुधवासरे भव्य उद्घाटनसमारोहस्य अनन्तरं 11 दिनानि यावत् प्रतियोगिताः निरन्तरं भविष्यन्ति। एताः स्पर्धाः आगामी मासस्य 8 दिनाङ्कपर्यन्तं निरन्तरं भविष्यन्ति। ध्यातव्यं वर्तते यत् अस्मिन् वर्षे भारतेन 64 क्रीडकैः सह क्रीडायाः इतिहासे बृहत्तमं दलं प्रेषितम् अस्ति इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।